श्रीनरसिंहऋणमोचनस्तोत्र देवानां कार्यसिद्ध सभास्तम्बसमुद्भवम् श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये लक्षान् लिङ्गितं वामाङ्गम् भयप्रदम् श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरं विदारणम् श्रीनरसिंहमहावीरम् नमामि ऋणमुक्तये स्मरणात् सर्वपापाग्नं कद्दुजं विशनाशनम् श्रीनरसिंहमहावीरं नमामि ऋणमुक्तये अन्तमाराधरम् शङ्ख खचक्राब्जायुधारिणम् श्रीनरसिंहमहावीरम् नमामि ऋणमुक्तये सिंहनादेन दन्तिभयदायकम् श्रीनरसिंहमहावीरं नमामि कोटिसूरत्प्रतिकाशं कोटिसूरत्प्रतीकाशं विचारीकनाशनं श्रीनरसिंहमहावीरं नमामि वेदान्तवेद्ययज्ञेशा ब्रह्मरुद्रादिसंस्तुतं श्रीनरसिंहमहावीरं नमामि ऋणमुक्तये इदन्यो पठते नित्यम् ऋणमोचकसञ्ज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुया इति श्रीनरसिंहपुराणे ऋणमोचनस्तोत्रं सम्पूर्णम्